आनङ्गतन्त्रविधिदर्शितकौशलानाम् आनन्दमन्दपरिघूर्णितमन्थराणां तारल्यमम्ब तव ताडितकर्णसीम्नां कामाक्षि खेलति कटाक्षनिरीक्षणानाम् आनङ्गतन्त्रविधिदर्शितकौशलानाम् is a compound word. Vidhidhas mahapranah. आनन्दमन्दपरिघूर्णितमन्थराणाम् is a compound word. Parighurnita ghas mahapranah. Mantharanam thas mahapranah. आनङ्गतन्त्रविधिदर्शितकौशलानाम् आनन्दमन्दपरिघूर्णितमन्थराणाम् तारल्यम् अम्ब तारल्यमम्ब तव ताडितकर्णसीम्नाम् is a compound word. कामाक्षि खेलति खामः प्रणः कटाक्षनिरीक्षणानाम् is a compound word. तारल्यमम्ब तव ताडितकर्णसीम्नां कामाक्षि खेलति कटाक्षनिरीक्षणानाम् आनङ्गतन्त्रविधिदर्शितकौशलानाम् आनन्दमन्दपरिघूर्णितमन्थराणाम् तारल्यमम्ब तव ताडितकर्णसीम्नां कामाक्षि खेलति कटाक्षनिरीक्षणानाम् कल्लोलितेन करुणारसवेल्लितेन कल्माषितेन कमनीयमृदुस्मितेन मामञ्चितेन तव किञ्चन कुञ्चितेन कामाक्षि तेन शिशिरीकुरु वीक्षितेन कल्लोलितेन करुणारसवेल्लितेन is a compound word. कल्माषितेन कमनीयमृदुस्मितेन is a compound word. कल्लोलितेन करुणारसवेल्लितेन कल्माषितेन कमनीयमृदुस्मितेन माम् अंचितेन मामञ्चितेन तव किञ्चन कुञ्चितेन कामाक्षि तेन शिशिरीकुरु is a compound word. वीक्षितेन मामञ्चितेन तव किञ्चन कुञ्चितेन कामाक्षि तेन शिशिरीकुरु वीक्षितेन कल्लोलितेन करुणारसवेल्लितेन कल्माषितेन कमनीयमृदुस्मितेन मामञ्चितेन तव किञ्चन कुञ्चितेन कामाक्षि तेन शिशिरीकुरु वीक्षितेन